सर्वत्र देवी नाम संकीर्तनं श्रीमहादेव्यै नमः। ओं श्री गुरुभ्यो नमः। देवी नारायणीयं दशकं 2 हयग्रीवकथा। ऋणेषु दैत्येषु हतेषु देवाः पुरा प्रहृष्टाः सहधादृशर्वाः ययक्षवो यज्ञपतिं विनीताः प्रपेदिरे विष्णुमनन्तवीर्यं दृष्ट्वा जनिद्रावशगं प्रभुं तमधिज्य चापाग्रसमर्पितास्यम् आश्चर्यमापुर्विबुधा न कोऽपि प्राबोधयत् तं खलु पापभीत्याम् हरे सदानीमजसृष्टवम्र्या मुखार्पणा कुञ्चितचापमौर्वी भग्ना धनुश्चार्जवमापसद्यस्तेनाभवत् सोऽपि निकृत्तकण्ठः कायाशिरस्तुत्पतितं मुरारे पश्यत्सु देवेषु पपातसिन्धौ चेतः सुराणां कदने निमग्नं हा हेदि शब्दः सुमहानभूच्च किमत्र कृत्यं पतिते हरौ नः कुर्मः कथं वेति मिथो ब्रुवाणान् देवान् विधाताः भवेन्न कार्यमकारणं दैवमहो बलीयः ध्यायेत देवीं करुणार्द्रचित्तां ब्रह्माण्डसृष्ट्यादिकहेतुभूतां सर्वाणि कार्याणि विधास्यतेन सा सर्वशक्ता सगुणा गुणा च इत्यूचुषः प्रेरणया विधातुस्त्वामेव वेदानुनुवुः सुराश्च दिवि स्थिता देवगणां स्वमार्थ भद्रं भवेद्वो हरिणीदृशेन दैत्यो हयग्रीव इति प्रसिद्धो मयैव दत्तेन वरेण वीर वेदान्मुनिंश्चापि हयास्यमात्रवध्यो भृशं पीडयदि प्रभावात् दैवेन कृतं हरिशीर्षमद्य संयोज्यतां वाजिशिरोस्य काये ततो हयग्रीवतया मुरारिर्दैत्यं हयग्रीवमरं निहन्ताम् त्वमेव मुक्त्वा सदयं तिरोधास्त्वष्ट्राकबन्ध्वश्वशिरो मुरारे संयोजितं पश्यति देवसङ्घे हयाननः श्रीहरिरुत्थितोऽभूत् दैत्यं हयग्रीवमहन् हयास्यो रणे मुरारिस्त्वदनुग्रहेण सदा जगन्मङ्गलदे त्वदीयाः पतन्तु मे मूर्ध्नि कृपा कटाक्षाः। सर्वत्र देवी नाम संकीर्तनं श्रीमहादेव्यै नमः। ओं श्री गुरुभ्यो नमः।